हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं जद्भूतं जच्च भाव्यम् उतामृतत्वशेषानो जदन्नेनातिरोहति। एतावानस्य महिमा तु ज्यायांश्च पूरुषः पादोऽस्य विख्वा भूतानि त्रिपादस्यामृतं दिवि। त्रिपादूर्ध्व उदयत्पुरुषः पादोऽसेहा भवत्पुनः ततो विख्वं व्यक्रामत्साशनानशने अभि। ततो विराड जायत विराजो अधिपूरुषः स जातो अत्यरिचत पश्चाद्भूमिमथो पुरः। तस्मात् सर्वहुतः संभृतं पृखदाज्यं पशुंस्तांश्चक्रे वायव्या नारण्या ग्राम्याश्च जे। तस्मात् जज्ञात् सर्वहुतरिचः सामानि जगिरे छन्दागुंसि जगिरे तस्माद् यजुस्तस्माद् जायत। तस्मादश्वा अजायन्त जे केचोभयादतः गावो ह जगिरे तस्मात् तस्माज्जजाता अजावयः। तं जज्ञं बहिर्खि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च जे। जत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते। ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैश्यः पद्भ्यागुं शूद्रो अजायत। चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत। श्रोत्राद्वायुश्च प्राणाश्च मुखादग्निरजायत। नाभ्या आसीदन्तरिक्षगुं श्रीष्णोऽद्योः समवर्तत। पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन्। जत्पुरुषेण हविखा देवा जज्ञमतन्वत। वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मः शरद्धविः। सप्तास्यासन् परिधजस्त्रिः सप्त समिधः कृताः। देवा जज्ञं तन्वाना अबध्नन् पुरुषं पशुम्। जगेन जज्ञमयजन्त देवास्थानि धर्माणि प्रथमान्यासन्। तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ शान्तिः शान्तिः शान्तिः।